నారాయణీయం దశకం 50 तरलमधुकृद्बृन्दे बृन्दावने तमनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसखो देव श्रीमन्विचेरितधारयन् गवलमुरलीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने किमिव न बभो सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्रक्षेत्राधिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनादः सञ्चारयन् खलु वात्सकम् क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितं तमतचरणे विभ्रामयन्मुहुरुच्चकैः कुहचनं महावृक्षे चिक्षेपितक्षतजीवितं निपतति महादैत्यै जात्या निपतति महादैत्यै जात्या दुरात्मनि तत्क्षणं निपतनजव क्षुण्णक्षोणि रुहक्षतकानने दिवि बृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभितलतमामूर्धन्योर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरः सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगर्तुं प्रेक्षा मासुर्भकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निगिलन्नग्निं प्रख्यं पुनर्द्रुतमुद्वमन् दलयितु मगात्रोट्याः कोट्या तदा स्वभावान् विभो जलजनविधाचुञ्चु छञ्चूकं प्रगृह्य दधार तं सपदि सहजां संद्रष्टुं वा मृतां खलु पूतनाम् अनुजमघामप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनो गणे किरति सुमनो वृन्दं बृन्दावनाद् गृहमय्यथाः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्य राधारूढमोदमुदीक्षितः जनितजननी नन्दः समीरणमन्दिरा प्रथितव वसते सौरे दूरीकुरुष्व ममामयान् नारायण अखिल गुरो भगवन् नमस्ते।